श्री शारदा सूक्तम् मंगलाचरणम्। ओम श्री गणेशाय नमः। ओम ऐं ह्रीं श्रीं वाग्देव्यै नमः। वन्दे शारदां देवी वीणापुस्तकधारिणी हंसवाहनसंयुक्तां ज्ञानदीपप्रकाशिनी श्वेतांबरधरां शान्तां चन्द्रकोटिसमप्रभां वरदाभयहस्तां तां विद्यादानरतां भजे। या वेदानां जननी दिव्यवाग्विलासकारिणी कवीनां हृदये नित्यं प्रेरणां सम्प्रयच्छति। मूकं वाचालयेत् देवी जडं कुर्यात् बुधं छिन्नात्। तस्यै नमो महादेव्या बुद्धिशक्तिप्रदायिन्यै। यस्या ककक्षमात्रेण विज्ञानं जायते ध्रुवम्। अविद्यान्धतमो नश्येत् दीप इव तमो गृहे। वीणारवप्रमोदेन चेतांसि विमलानि च। भक्तानां हृदये नित्यं भावसिन्धुः प्रवर्धयते। पुस्तकं ज्ञानरूपं तदक्षमाला शुभप्रदा। यस्याकरे विराजेते सा मे सिद्धिं प्रयच्छतु। हंसवाहनमारूढा निर्मला ज्ञानदायिनी। विवेकं वितनोद्वाशो संसारार्णवतारिणी। बालानां बुद्धिवृद्ध्यर्थं साधूनां मोक्षसिद्धये। गृहाणस्तुतिमेतां त्वं मातः करुणया शुभे। कवित्वं मधुरान्वाणी स्मृतिं मेधां च देहि मे। संशयानां विनाशाय प्रकाशं कुरु मे हृदि। नमस्ते जगदाधारे नमस्ते भक्तवत्सले। नमस्ते सर्वविद्येऽम्ब नमस्ते शारदे शुभे। स्फुरतु मे सदा वाणी संस्कृतामृतवर्षिणी। त्वत्पादपङ्कजध्यानात् सर्वसिद्धिर्विजृम्भते। विद्यां बुद्धिं च मेधां च सौभाग्यं काव्यसम्पदं। प्रसीद मातः शारदे भक्तवत्सलरूपिणी मलश्रुभी। यः पठे शारदा सूक्तं श्रद्धा भक्तिसमन्वितः। तस्य वाणी प्रसन्ना स्याद् विद्यालाभः पदे पदे।